जय श्री कृष्ण दशकं 3 श्लोका 6 to 10 प्रैक्टिस भवद्भक्तिस्तावत् प्रमुखमधुरात् त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् भवद्भक्तिस्तावत् प्रमुखमधुरात् त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन्धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते विधूय क्लेशान् मे कुरु चरणयुग्मन्धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान् प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहाधीश
त्वयि खलु पराञ्चोऽपि सुखिनः त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन झटिति कुरु मां कंसदमन मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूत् वरद गदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमन किमुक्तैर्भूयोभेस् तव हि करुणा यावदुदियात् तव हि करुणा यावदुदियात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुति निषेवा विरचयन् किमुक्तैर्भूयोभेस्तव हि करुणा यावदुदियात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते।